गुरुभ्यो नमः श्रीमद्भगवद्गीता पदुनाल्कवाध्यायं गुणत्रयविभागयोगम् पदहारवश्लोकम् कर्मणस् सुकृतस्याहुस्सात्विकं निर्मलं फलम् रजसस्तु फलं दुःखमज्ञानं तमसः फलम् సాత్విక కార్యములు సుఖ జ్ఞాన వైరాగ్యములను ఇస్తాయి. రజోగుణ కార్యములు దుఃఖాన్ని మరియు తమోగుణ కార్యములు అజ్ఞానపు చీకటిని కలుగజేస్తాయి. కర్మణః కర్మణః సుకృతస్యః సుకృతస్యః कर्मणः सुकृतस्यहुः कर्मणः सुकृतस्याहुः सात्विकम् सात्विकम् निर्मलम् निर्मलम् फलम् फलम् सात्विकम् निर्मलम् फलम् सात्विकम् निर्मलम् फलम् कर्मणः सुकृतस्याहु सात्विकं निर्मलं फलम् कर्मणः सुकृतस्याहु सात्विकं निर्मलं फलम् रजसस्तु रजसस्तु फलं फलं दुःखं दुःखम् रजसस्तु फलं दुःख रजसस्तु फलम् दुःखम् अज्ञानम् अज्ञानम् तमसः तमसः फलम् फलम् अज्ञानम् तमसः फलम् अज्ञानम् तमसः फलम् रजसस्तु फलं दुःखम् अज्ञानम् तमसः फलम् रजसस्तु फलं दुःखमज्ञानं तमसः फलम् कर्मणः कर्मणः सुकृतस्याहुः सुकृतस्याहुः कर्मणः सुकृतस्याहुः कर्मणः सुकृतस्याहुः सात्विकम् सात्विकं निर्मलम् निर्मलम् फलम् फलम् सात्विकं निर्मलम् फलम् सात्विकं निर्मलम् फलम् कर्मणः सुकृतस्यहुः सात्विकम् निर्मलम् फलम् कर्मणः सुकृतस्याहुः सात्विकम् निर्मलम् फलम् रजसस्तु रजसस्तु फलं फलं दुःखम् दुःखम् रजसस्तु फलं दुःखम् रजसस्तु फलं दुःखम् अज्ञानम् अज्ञानम् तमसः तमसः फलं फलम् अज्ञानम् तमसः फलम् अज्ञानं तमसः फलम् रजसस्तु फलं दुःखमज्ञानं तमसः फलम् रजसस्तु फलम् दुःखमज्ञानं तमसः फलम् कर्मणस्तु कृतस्याहुः कर्मणस् सुकृतस्याहुः सात्विकं निर्मलं फलम् सात्विकं निर्मलं फलम् रजसस्तु फलं दुःखम् रजसस्तु फलं दुःखम् अज्ञानं तमसः फलम् अज्ञानं तमसः फलम् कर्मणः सुकृतस्याहुः कर्मणः सुकृतस्याहुः सात्विकम् निर्मलं फलम् सात्विकम् निर्मलं फलम् रजसस्तु फलं दुःखम् रजसस्तु फलम् दुःखम् अज्ञानं तमसः फलम् अज्ञानं तमसः फलम् कर्मणः सुकृतस्याहुः सात्त्विकं निर्मलं फलम् कर्मणः सुकृतस्याहुः सात्विकं निर्मलं फलम् रजसस्तु फलं दुःखम् अज्ञानं तमसः फलम् रजसस्तु फलं दुःखम् अज्ञानं तमसः फलम् कर्मणः सुकृतस्याहुः सात्विकम् निर्मलम् फलम् कर्मणः सुकृतस्याहुः सात्विकम् निर्मलम् फलम् रजसस्तु फलं दुःखम् अज्ञानं तमसः फलम् रजसस्तु फलम् दुःखम् अज्ञानं तमसः फलम् कर्मणस् सुकृतस्याहुः सात्त्विकम् निर्मलम् फलम् रजसस्तु फलम् दुःखम् अज्ञानं तमसः फलम् कर्मणः सुकृतस्याहुः सात्विकं निर्मलं फलम् रजसस्तु फलं दुःखम् अज्ञानं तमसः फलम् कर्मणः सुकृतस्याहुः सात्विकं निर्मलं फलम् रजसस्तु फलं सुखम् अज्ञानम् तमसः फलम् कर्मणः सुकृतस्याहुः सात्विकम् निर्मलम् फलम् रजसस्तु फलम् दुःखम् अज्ञानम् तमसः फलम् कर्मणः सुकृतस्याहुः सात्विकम् निर्मलम् फलम् कर्मणः सुकृतस्याहुः सात्विकं निर्मलं फलम् रजसस्तु फलं दुःखमज्ञानं तमसः फलम् रजसस्तु फलं दुःखमज्ञानं तमसः फलम् कर्मणः सुकृतस्याहुः सात्विकं निर्मलं फलम् कर्मणः सुकृतस्याहुः सात्विकं निर्मलं फलम् रजसस्तु फलं दुःखमज्ञानं तमसः फलम् रजसस्तु फलं दुःखमज्ञानं तमसः फलम् कर्मणः सुकृतस्याहुः सात्त्विकं निर्मलं फलम् कर्मणः सुकृतस्याहुः सात्विकं निर्मलम् फलम् रजसस्तु फलं दुःखमज्ञानम् तमसः फलम् रजसस्तु फलम् दुःखमज्ञानम् तमसः फलम् कर्मणः सुकृतस्याहुः सात्त्विकं निर्मलं फलम् रजसस्तु फलं दुःखमज्ञानं तमसः फलम् कर्मणः सुकृतस्याहुः सात्विकं निर्मलं फलम् रजसस्तु फलं दुःखमज्ञानं तमसः फलम् कर्मणः सुकृतस्याहुः सात्विकं निर्मलं फलम् रजसस्तु फलं दुःखमज्ञानं तमसः फलम् कर्मणः सुकृतस्याहुः सात्विकं निर्मलं फलम् रजसस्तु फलं दुःखमज्ञानं तमसः फलम् कर्मणः सुकृतस्याहुः सात्विकं निर्मलं फलम् रजसस्तु फलं दुःखमज्ञानं तमसः फलम् कर्मणः सुकृतस्याहुः सात्विकं निर्मलं फलम् रजसस्तु फलं दुःखमज्ञानं तमसः फलम् कर्मणः सुकृतस्याहुः सात्विकं फलम् रजसस्तु फलं दुःखमसः कर्मणः सुकृतस्याहुः सात्विकं निर्मलं फलम् रजसस्तु फलं दुःखमज्ञानं तमसः फलम् कर्मणः सुकृतस्याहुः सात्विकम् निर्मलम् फलम् रजसस्तु फलम् दुःखमज्ञानम् तमसः फलम् सर्वम् श्रीकृष्णार्पणमस्तु